श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। श्रीमद्भागवते द्वितीयस्कन्धे सप्तमोऽध्यायः। ब्रह्मोवाच यत्रोद्यतः क्षितितलोद्धरणाय बिभ्रत् क्रौडीं तनुं सकलयज्ञमयीम् अनन्तः अन्तर्महार्णव उपागतमादिदैत्यं तं दंष्ट्रयाद्रिमिव वज्रधरो ददार। ब्रह्मोवाच यत्रोद्यतः क्षितितलोद्धरणाय बिभ्रत् क्रौडीं तनुं सकलयज्ञमयीम् अनन्तः अन्तर्महार्णव उपागतमादिदैत्यं तं दंष्ट्रयाद्रिमिव वज्रधरो ददार। जातो रुचेरजनयत् सुयमान् सुयज्ञ आकूतिसूनुरमरानथ दक्षिणायां लोकत्रयस्य महतीमहरत् यदार्तिं स्वायम्भुवेन मनुना हरिरित्यनूक्तः। जज्ञे च कर्दमगृहे द्विजदेवहूत्यां स्त्रीभिः समं नवभिरात्मगतिं स्वमात्रे ऊचे ययात्मशमलं गुणसङ्गपङ्गम् अस्मिन् विधूय कपिलस्य गतिं प्रपेदे। अत्रेरपत्यमभिकाङ्क्षत आह तुष्टो दत्तो मयाहमिति यद्भगवान् स दत्तः यत्पादपङ्कजपरागपवित्रदेहाः योगर्धिमापुरुभयीं यदुहैहयाद्याः। तप्तं तपो विविधलोकसिसृक्षया मे आदौ सनात् स्वतपसः स चतुस्सनोऽभूत् प्राक्कल्पसम्प्लवविनष्टमिहात्मतत्त्वं सम्यक् जगादमुनयो यदचक्षतात्मन्। धर्मस्य दक्षदुहितर्यजनिष्ठमूर्त्यां नारायणो नर इति स्वतपप्रभावः दृष्ट्वात्मनो भगवतो नियमावलोपं देव्यस्त्वनङ्गपृतना घटितुं न शेकुः। कामं दहन्ति कृतिनो ननु रोषदृष्ट्या रोषं दहन्तमुदतेन दहन्त्यसह्यं सोऽयं यदन्तरमलं प्रविशन् बिभेति कामः कथं नु पुनरस्य मनस्रयेत। विद्धः सपत्न्युदिदपत्रिभिरन्ति राज्ञो बालोऽपि सन्नुपगतस्तपसेवनानि तस्मै यदा ध्रुवगतिं गृणते प्रसन्नो दिव्यास्तु वन्दिमुनयो यदुपर्यधस्ताद्। यद्वेनमुत्पथगतं द्विजवाक्यवज्रविप्लुष्टपौरुषभगं निरये पतन्दं त्रात्वार्थितो जगदि पुत्रपदं च लेभे दुग्धावसूनि वसुधा सकलानि येन। नाभेरसा वृषभास सुदेवि सूनुः यो वै चचार समदृग्जडयोगचर्यां यत्पारमहंस्यमृषयः पदमामनन्ति स्वस्थः प्रशान्तकर्णः परिमुक्तसङ्गः। सत्रे ममास भगवान् हयशीरशाधो साक्षात् स यज्ञपुरुषः तपनीयवर्णः छन्दोमयो मखमयोऽखिलदेवतात्मा वाचो बभूवुरुषतीः श्वसतोऽस्य नस्तः। मत्स्यो युगान्तसमये मनुनोपलब्धः क्षोणीमयो निखिलजीवनिकायकेतः। विस्रंसितानुरुभये सलिले मुखान्मे आदाय तत्र विजहारः वेदमार्गान् क्षीरोदधावमरदानवयूथपानाम् उन्मध्नताम् अमृतलब्धय आदिदेवः। पृष्ठेन कच्छपवपुर्विदधार गोत्रं निद्राक्षणोद्रिपरिवर्तकशाणकण्डूः। त्रैविष्टपोरुभयहास नृसिंहरूपं कृत्वा भ्रमद्भ्रुकुटिदंष्ट्रकराळवक्त्रं दैत्येन्द्रमाशु गदयाभिपदन्दमारात् ऊरौ निपात्य विददार नखैः स्फुरन्तम्। अन्धःसरस्युरुबलेन पदे गृहीतो ग्राहेण यूथपदिरम्बुजहस्त आर्तः आहेदमादिपुरुषाखिललोकनाथ तीर्थस्रवश्रवणमङ्गलनामधेय। श्रुत्वा हरिस्तमरणार्तिनमप्रमेयः चक्रायुधः
पदगराजभुजाधिरूढः चक्रेण नक्रवदनं विनिपाट्य तस्मात् हस्ते प्रगृह्य भगवान् कृपयोज्जहार ज्यायान् गुणैरवरजोऽप्यदिदे सुतानां लोकान् विचक्रम इमान् यदधाधि यज्ञः क्ष्मां वामनेन जगृहे त्रिपदच्छलेन याज्ञामृते पथि चरन् प्रभुभिर्न चाल्यः नार्थो बलेरयमुरुक्रमपादशौचम् आपशिखा धृतवतो विबुधाधिपत्यं यो वै प्रतिश्रुतमृतेन चिकीर्षदन्यत् आत्मानमङ्गशिरसा हरयेऽभिमेने तुभ्यं च नारदभृशं भगवान् विवृद्ध भावेन साधु परितुष्ट उवाच योगं ज्ञानं च भागवतमात्मसतत्त्वदीपं यद्वासुदेवशरणा विदुरञ्जसैव चक्रं च दिक्ष्व विहतं दशसुस्वतेजो मन्वन्तरेषु मनुवंशधरो बिभर्ति दुष्टेषु राजसु दमं व्यदधात् स्वकीर्तिं सत्ये त्रिपृष्ठ उशतीं प्रथयन् चरित्रैः धन्वन्तरिश्च भगवान् स्वयमेव कीर्तिः नाम्ना नृणां पुरुरुजां रुज आशुहन्ति यज्ञे च भागममृतायुरवावरुन्ध आयुश्च वेदमनुशास्त्यवतीर्य लोके क्षत्रं क्षयाय विधिनोपभृतं महात्मा ब्रह्मधृगुज्झितपथं नरकार्तिरिप्सु उद्धन्त्यसाववनिकण्ठकमुग्रवीर्यः त्रिसप्तकृत्व उरुधारपरश्वधेन अस्मत्प्रसादसुमुखः कलया कलेशः इक्ष्वाकुवंश अवतीर्य गुरोर्निदेशे तिष्ठन् वनं सदयितानुज आविवेश यस्मिन् विरुध्य दशकन्धर आर्तिमार्च्छते यस्मै यदा दुधधिरूढभयाङ्गवेपो मार्गं सपद्य रिपुरं हरवद्दिथक्षोः दूरे सुहृन्मथितरोषसुषोणदृष्ट्या तातप्यमानमकरोरगनक्रचक्रः वक्षस्थलस्पर्शरुग्णमहेन्द्रवाह दन्तैर्विडम्बितककुब्जुष ऊढहासं सद्योऽसुभिः सह विनेष्यति दारहर्तुः विस्फूर्जितैर्धनुष उच्चरतोऽधिसैन्ये भूमे सुरेतरवरूथविमर्दितायाः क्लेशव्ययाय कलयासितकृष्णकेशः जातः करिष्यति जनानुपलक्ष्य मार्गः कर्माणि चात्ममहिमोपनिबन्धनानि तोकेन जीवहरणं यदुलूकिकायाः त्रैमासिकस्य च पदाशकटोपवृत्तः यद्रिङ्गतान्दरगतेन दिवि स्पृशोर्वा उन्मूलनं त्वितरथार्जुनयोर्न भाव्यं यद्वै व्रजे व्रजपशून् विशतोऽयपीथान् पालांस्त्वजीवयदनुग्रहदृष्टिवृष्ट्या तच्छुद्धयेति विषवीर्यविलोलजिह्वम् उच्चाटयिष्यदुरगं विहरन् हृदन्याम् तत्कर्म दिव्यमिव यन्निशि निश्चयानं दावाग्निना शुचिवने परिदह्यमाने उन्नेष्यति व्रजमतो वसितान्तकालं नेत्रे पिधाय सफलोऽनधिगम्य वीर्यः गृह्णीत यदुपबन्धममुष्यमाता शुल्बं सुतस्य न तु तदमुष्यमाति यजृम्भतोऽस्य वदने भुवनानि गोपी संवीक्ष्य शङ्गितमनाः प्रतिबोधितासीत् नन्दं च मोक्ष्यति भयाद्वरुणस्य पाशात् गोपान् बिलेषु पिहितान् मयसूनुना च अह्न्यापृतं निशिशयानमतिश्रमेण लोकं विकुण्ठमुपनेष्यति गोकुलं स्म गोपैर्मखे प्रतिहते व्रजविप्लवाय देवेऽभिवर्षति पशून् कृपयारिरक्षुः धर्तोच्छिलीन्द्रमिव 7 दिनानि 7 वर्षो महीध्रमनखैककरे सलीलं क्रीडन् वने निशिनिशाकररश्मिगौर्यां रासोन्मुखः कलपदायतमूर्च्छितेन उद्दीपितस्मररुजां व्रजभृद्वधूनां हर्तुर्हरिष्यति शिरोधनदानुगस्य ये च प्रलम्बखरदर्दुरकेश्यरिष्टमल्लेफकंसयवनाः कुजपौण्ड्रकाद्याः
अन्ये च शाल्वकपिबल्वलदन्तवक्त्र सप्तोक्षशम्बरविदूरथरुक्मिमुख्याः एवामृते समितिशालिन आत्तचापाः काम्बोजमत्स्य कुरुकैकयसृञ्जयाद्याः यास्यन्द्यदर्शनमलं बलपार्थभीम व्याजाह्वयेन हरिणा निलयं तदीयं कालेन मीलितधियामवमृश्य नृणां स्तोकायुषां स्वनिगमो बत दूरपारः आविर्हितस्त्वनुयुगं सहि सत्यवत्यां वेतद्रुमं विटपशो विभजिष्यति स्म देवद्विषां निगमवर्त्मनि निष्ठितानां पूर्भिर्मयेन विहिताभिरदृश्यतूर्भिः लोकान् घ्नतां मतिविमोहमतिप्रलोभं वेषं विधाय बहुभाष्यत औपधर्म्यं यर्ह्यालयेष्वपि सतां न हरेः कथा स्युः पाखण्डिनो द्विजजना वृषला नृदेवाः स्वाहा स्वथा वषडिति स्म गिरो न यत्र शास्ता भविष्यति कलेर्भगवान् युगान्ते सर्गे तपोहमृषयो नवये प्रजेशाः स्थाने च धर्ममखमन्वमरावनीशाः अन्ते त्वधर्महरमन्युवशासुराद्याः मायाविभूतय इमाः पुरुशक्तिभाजः विष्णोर्नुवीर्यगणनां कथमोर्हतीह यः पार्थिवान्यपि कविर्विममे रजांसि चस्कम्भयस्वरं हसास्खलता त्रिपृष्ठं यस्मात्त्रिसाम्य सदनादुरुकम्पयानं नान्दं विदाम्यहममी मुनयोग्रजास्ते मायाबलस्य पुरुषस्य कुतो परो ये गायन् गुणान् दशशतानन आदिदेवः शेषोऽधुनापि समवस्यति नास्य पारम् येषां स एव भगवान् दययेद् अनन्तः सर्वात्मनाश्रितपदो यदि निर्व्यलीकं ते दुस्तराम् अतितरन्ति च देवमायां नैषां ममाहमिति धीः श्वसृगालभक्ष्ये वेदाहमङ्कपरमस्य हि योगमायां यूयं भवश्च भगवान् अथ दैत्यवर्यः पत्नी मनोः स च मनुश्च तदात्मजाश्च प्राचीनबर्हिर्रिपुरङ्ग उत ध्रुवश्च इक्ष्वाकुरैलमुचुकुन्दविदेहगाधि रघुअम्बरीषसगरागयनाहुषाद्याः मान्धात्रलर्कशतधन्वनुरन्ति देवा देवव्रतो बलिरमूर्तरयो दिलीपः सौभर्युतङ्गशिपिदेवलपिप्पलाद सारस्वतोद्धव पराशर भूरिषेणाः येन्ये विभीषण हनूमदुबेन्द्रदत्त पार्थार्चिषेण विदुरश्रुतदेववर्याः ते वै विदन्त्यतितरन्ति च देवमायां स्त्रीशूद्रहूणशबरा अपि पापजीवाः यद्यद्भुतक्रमपरायणशीलशिक्षाः तिर्यग्जना अपि किमु श्रुतधारणाये शश्वत्प्रशान्तमभयं प्रतिबोधमात्रं शुद्धं समं सदसतः परमात्मतत्त्वं शब्दो न यत्र पुरुकारकवान् क्रियार्थो मायापरैत्यभिमुखे च विलज्जमाना तद्वै पदं भगवतः परमस्य पुंसो ब्रह्मेदि यद्विदुरजस्रसुखं विशोकं सद्र्यङ्नियम्य यतयो यमकर्तहेतिं जह्युस्वराडिव निपानखनित्रमिन्द्रः सश्रेयसामपि विभुर्भगवान् यतोऽस्य भावस्वभावविहितस्य सतः प्रसिद्धिः देहे स्वधादुविगमेनु विशीर्यमाणे व्योमेव तत्र पुरुषो न विशीर्यतेजः सोऽयं ते भिहितस्तात् भगवान् विश्वभावनः समासेन हरेर्नान्यत् अन्यस्मात् सदसच्चयत् इदं भागवतं नाम यन्मे भगवतोदितं सङ्ग्रहोऽयं विभूतीनां त्वमेतत् विपुलीकुरु यथा हरौ भगवति नृणां भक्तिर्भविष्यति सर्वात्मन्यखिलाधारे इति सङ्कल्प्य वर्णय मायां वर्णयतो मुष्य ईश्वरस्यानुमोदतः शृण्वतः श्रद्धया नित्यं माययात्मानमुह्यति मायां वर्णयतो मुष्य ईश्वरस्यानुमोदतः शृण्वतः श्रद्धया नित्यं
माययात्मानमुह्यति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे ब्रह्मनारदसंवादे सप्तमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।